यजमानभाले स्वस्ति तिलकं कुर्यात्। ॐ मा स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु। विद्यावन्तं यशस्वीकरणकमलेभ्यो नमः। विश्वदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। उभयो दिव्यन्तरिक्षे पयोधाः पयद्वतीः प्रदिशः सन्तु मह्यं पयस्नानं समर्पयामि मादेश्वरि गङ्गादिव्यै नमः। पयस्नानान्ते शुद्ध्योदकस्नानम्। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्त आश्विनाः शीतः शीताक्षो रुणस्ते रुद्राय पशुपतये कर्णादम्मा अवलिप्ता रुद्रा नमो रूपाः पारजम्याः जगवदिने जनमो पर्मिने चपरोधिने जनमः श्रुताय च श्रुतसेनाय जनमो धुम्भियाय चाहनन्याय च इदं विस्फुर्विजगरमेत्रेधानि दधे पदम्ब समूढमुदीयपाग्सुरे स्वाहा। हिमानि गन्धाक्षरपजुपाणिं दुर्वाङ्कुराणबिल्वपत्रप्रक्षालनं मुखप्रक्षालनार्थे गङ्गोदकं समर्पयामि। आरारदिक्यमां ज्वालामालिन्यै नमः। हरिं रत्नेश्वर्यै नमः। सर्वोपचारार्थे गन्धाक्षरपजुपाणिं समर्पयामि। ज्वालाकरालमत्युग्रं मशेषासुरसूदनं त्रिशूलं पादनो भीतिर्भद्रकालिं नमोऽस्तुते। ॐ इदग्गुं हविः प्रजननं मे यस्तु दशवीरग्गं सर्वगणग्गो स्वस्यै आत्मधनि प्रजा धनि पशु धनि लोकसं